गृहाणाम् आदिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणी सा सुधामूर्ति सुधागात्रा सुधासनः विस्मयस्थानसम्भूतां पीडां हरतु मे विदुः। भूमिपुत्रो महातेज जगदां भयकृत्सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगदां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्ष सदा लोकहिते रतः अनेकशश्च सम्पूर्ण पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्तारागृहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारा प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिरो महावक्त्रो दीर्घदंष्ट्रो महाबलः अनतश्चोर्ध्वकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्णैश्च शतशोस्तसहस्रशः उत्पातरूपो जगदां पीडां हरतु मे तमः।